भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् अयोध्याकाण्डं पञ्चदशाधिकशततमः सर्गः। नन्दिग्रामनिवासः। ततो निक्षिप्य मातृसह अयोध्यायां दृढव्रतः भरतः शोकसन्तप्तः गुरुनिदमताब्रवीम् नन्दिग्रामं गमिष्यामि सर्वानामन्त्रयेद्यवः तत्र दुःखमिदं सर्वं सहिष्ये राघवं विना गदच्च हि दिवं राजा वनस्तच्च गुरुर्मम रामं प्रदीक्षे राज्याय स हि राजा महायशाः। एतत् श्रुत्वा शुभं वाक्यं भरतस्य महात्मनः अब्रुवन् मन्त्रिणः सर्वे वसिष्ठश्च पुरोहितः सदृशं श्लाघनीयं च यदुक्तं भरतत्वया वचनं भ्रातृवात्सल्याद् अनुरूपं तथैव तद् नित्यं ते बन्धुलुब्धस्य तिष्ठतो भ्रातृसौहृदे आर्यमार्गं प्रपन्नस्य नानुमन्येत कः पुमान्। मन्त्रिणां वचनं श्रुत्वा यदाभिलषितं प्रियम् अब्रवीत् सारथिं वाक्यं रतो मे युज्यतामिति। प्रकृष्टवदनः सर्वा मातृसमभिवाद्य सः आरुरोह रथं श्रीमान् शत्रुघ्नेन समन्वितः। आरुह्य च रथं शीघ्रं शत्रुघ्नभरदावुभं ययतु परमप्रीतौ वृतौ मन्त्रिपुरोहितैः। अग्रदो गुरवस्तत्र वसिष्ठप्रमुखा द्विजाः प्रययुः प्राङ्मुखा सर्वे नन्दिग्रामो यतोऽभवत्। बलं च तदनाहूतं गजाश्वरथसङ्कुलं प्रययौ भरते याते सर्वे च पुरवासिनः। रतस्तसहि धर्मात्मा भरतो भ्रातृवत्सलः नन्दिग्रामं ययौ तूर्णं शिरस्यादाय पादुके। ततस्तु भरतक्षिप्रं नन्दिग्रामं प्रविश्य सः अवतीर्य रथात् तूर्णं गुरूनितमुवाचः। एतत् राज्यं मम भ्रात्रा दत्तं सन्न्यासवत् स्वयं योगक्षेमवहे तस्य पादुके हेमभूषिते। भरतः शिरसा कृत्वा सन्न्यासं पादुके ततः अब्रवीत् दुःखसन्तप्तः सर्वं प्रकृतिमण्डलं छत्रं धारयदक्षिप्रम् आर्यपादाभिमौ मतौ। आभ्यां राज्ये स्थितो धर्मः पादुकाभ्यां गुरोर्मम भ्रात्रा हि मयि सन्न्यासः निक्षिप्त सौहृदादयं तमिमं पालयिष्यामि राघवागमनं प्रति। क्षिप्रं संयोजयित्वा तु राघवस्य पुनः स्वयं चरणौ तौ तु रामस्य द्रक्ष्यामि सह पादुकौ। ततो निक्षिप्तभारोहं राघवेन समागतः निवेद्य गुरवे राज्यं भजिष्ये गुरुवर्तितां। राघवाय च सन्न्यासं तद्वे मे वरपादुके राज्यं चेदमयोध्यां च दूतपापो भवाम्यहम्। अभिषिक्ते तु काकुस्ते प्रकृष्टमुदिते जने प्रीतिर्मम यशश्चैव भवेद्राज्याच्च दुर्गुणम्। एवं तु विलपन् दीनः भरतः स महायशाः नन्दिग्रामे करोद्राज्यं दुःखितो मन्त्रिभिः सह। सवल्कलजटाधारी मुनिवेशधरप्रभुः नन्दिग्रामे वसद्वीरः ससैन्यो भरतस्तदा। रामागमनमाकाङ्क्षन् भरतो भ्रातृवत्सलः भ्रातुर्वचनकारी च प्रतिज्ञापारगस्तदा। पादुके त्वभिशिष्याद नन्दिग्रामे वसत्तदा। सवालव्यजनं क्षत्रं तारयामास स स्वयं भरतः शासनं सर्वं पादुकाभ्यां न्यवेदयन्। ततस्तु भरतः श्रीमान्
अभिषिष्यास्य पादुके तदधीनस्तदा राज्यं कारयामास सर्वदा यदा हि यत्कार्यमुपैदि किञ्चिन् उपायनं चोपहृतं महार्घं सपादुकाभ्यां प्रथमं निवेद्य चकार पश्चात् भरतो यथावन्। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे नन्दिग्रामनिवासो नाम पञ्चदशाधिकशततमः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।